നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी केरळराज्यात् कोच्चिराज्यात् दुबाय് राज्यं प्रति केरळसर्वकारस्य मिशन् समुद्रपद्धत्याम् अन्तर्भाव्य आरब्धमाना महानौकायात्रापद्धतिः साधारणयात्रिकानां कृते आश्वासजनकं भविष्यतीति कथ्यते। मा किं दशसहस्ररूप्यकेषु यात्रया साकं 200 किलो भारयुक्तानि अपि वस्तूनि यात्रिकाः वोढुं शक्नुवन्ति। अपि तु विमानयात्रावेलायां वर्धितमूल्यं परमतः 30 किलो भारयुक्तानि वस्तूनि एव वोढुं प्रभवन्ति। त्रिदिनादारभ्य चतुर्दिनं यावत् दैर्घ्यमानानां यात्रावेलायां भक्ष्यशयनालय विनोदकार्यक्रमाणि च भवेयुः। एकस्यां यात्रायां 200 यात्रिकाः गन्तुं शक्नुवन्ति। प्रतिमासं च वारद्वयसेवनमेव आविष्करोति। निजीयसंरम्भकाः एव महानौकासेवनं करिष्यति। दार्घास् द्वारा ताल्पर्यपत्रम् आह्वयति च इति मुख्यमन्त्री श्री वी डी सतीशन् महोदयः प्रस्तौति स्म। मुख्यमन्त्रिणे इतरमन्त्रिभ्यश्च यथाकालं शासनपरिशीलनं प्रदातुम् आगामिनि सेप्टेम्बर् मासस्य 4-5 दिनयोः आसूत्रणसङ्घः निश्चिकाय। डाटा अधिष्ठितभरण प्रबन्धकतलेषु एव परिशीलनं ददाति। कोळिकोड IIM कलाशालायामेव परिशीलनं करोति। अनन्तरं कर्मकरेभ्यः वैयक्तिककर्मकरेभ्यश्च परिशीलनं ददाति च। कालस्य परिणामे शासनमपि परिवर्तनीयम् इत्यस्य आधारे एव आसूत्रणसङ्घस्य निर्णयः। एतदर्थं प्रबन्धकविदग्धाः प्रशिक्षकसङ्घानां च सेवनं साहाय्यं च अभिलषणीयम्। भाविनि काले अपि अनवरतं परिशीलनं प्रदातुमेव आसूत्रणसङ्घस्य निर्णयः। धन्यवादः।